ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः कथपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र गतपाठः चतुर्विंशः पाठः प्रवृत्तः। अस्मिन् चतुर्विंशे पाठे वयं सर्वादौ तत्र नामी इति सूत्रगतं विचारं कृतवन्तः। तत्र विशिष्य नाम नामी इत्यस्य सूत्रस्य अपेक्षया कतेर्नामी इति वदेत्। यतोहि तत्र कति शब्दात् नामी परतः अयम् आरम्भः अथवा इदं सूत्रं यद्भवति तद् लब्धावकाशत्वं भजते। अतः कृत्वा तस्य निरवकाशत्वं नास्ति इति कृत्वा सन्निपातपरिभाषायाः तत्र बाधकतां न भजेत इदं सूत्रं नामी इति तत्र पूर्वपक्षः इति उत्थापितः आसीत्। ततः परं तत्र नाम प्रकृते आरम्भसामर्थ्यादेव नामी इति सूत्रारम्भसामर्थ्यात् रामाणाम् इत्यादावपि नामी इति दीर्घः सन्निपातपरिभाषां बाधित्वा निविशते इत्युच्यते। अतएव कतेर्नामी इति नोच्यते, नामी इत्येव उच्यते इति केचन उद्ग्रन्थस्थाः विचाराः व्याख्यात्रा नामीसूत्रसन्दर्भे ये विचारिताः ते अत्र अस्माभिः व्याख्याग्रन्थानुरोधेन किञ्चित् पठिताः। ततः परं सप्तम्याः विभक्तेः आरम्भः कृतः। तत्र सप्तमीविभक्तेः एकवचने रामशब्दात् ङिप्रत्यये परतः रामे इति रूपं साधितं। द्विवचने षष्ठीद्विवचनवत् रामयोः इति रूपम् ओसि परतः ओसि च इत्यनेन एत्वं तदनन्तरम् अयादेशं च विधाय अस्माभिः साधितं। ततः च सप्तमीविभक्तेः बहुवचने राम सु बहुवचने झल्लेत् इत्यनेन एत्वे रामे सु। ततः सकारस्य षकारः वक्तव्यः आदेशप्रत्ययोः इत्यनेन सूत्रेण। तत्र च अधिकारद्वयस्य अपेक्षा भवति इति कृत्वा तदधिकारसूत्रद्वयमपि अत्रैव पठितम्। अपदान्तस्य मूर्धन्यः इत्येकः अधिकारः इणुकोः इति च अपरः। ततश्च तत्र आदेशप्रत्यययोः इति सूत्रम् अपि अस्माभिः पठितं। तस्य च अर्थः इणकवर्गाभ्यां परस्य अपदान्तस्य आदेशः प्रत्ययावयवश्च यः सकारः तस्य मूर्धन्यादेशः स्यात् इति तस्य अर्थः दृष्टः। ततः प्रकृते अस्य सूत्रस्य उदाहरणद्वयमपि चिन्तितं। यद्यपि बहूनि उदाहरणानि सन्ति, बहुषु स्थलेषु सूत्रस्यास्य अग्रे प्रयोगः भविष्यति, तथापि सामान्येन अत्रैव सूत्रार्थः अस्माकम् अधिगतः भवतु इति कृत्वा अवगतः भवतु इति कृत्वा तस्य एकमेकम् उदाहरणं दत्तम्। आदेशभूतस्य आदेशात्मकस्य सकारस्य षत्वस्य उदाहरणं सिषेध इति षिधधातोः लिटः प्रयोगः दृष्टः। तदनन्तरं तत्र प्रत्ययावयवसकारस्य षत्वस्य च
अस्माभिः तत्र रामेषु इति उदाहरणं प्रकृते यत् स्वीकृतं वर्तते अथवा यद् उपस्थितं वर्तते तदेव अत्र गृहीतम्। ततश्च एतावन्तं विषयम् उक्त्वा ततः परं प्रौढमनोरमा-ग्रन्थस्थः कश्चन विचारः व्याख्यात्रा यः आरब्धः वर्तते तस्य विचारस्य किञ्चित् श्रवणं वयं कुर्वन्तः स्मः गते पाठे। तत्र अयमपि विचारः अन्ते कृतः यत् आदेशप्रत्ययोः इत्यत्र एका एव षष्ठी भेद अर्थद्वयं भजते। सा प्रत्ययविषये तु अवयवार्थिका भवति, आदेशविषये च अभेदार्थिका भवति इति तत्रोक्तम्। तस्मिन्नेव सन्दर्भे तत्र व्याख्यायां गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थं, पङ्क्तिद्वयमेव पठामि, तेन विषयः अपि पुनः स्मृतः भविष्यति। इतः प्रौढमनोरमायां तु आदेशप्रत्ययोः इत्येका षष्ठी प्रत्ययविषये अवयवार्थिका, आदेशविषये चाभेदार्थिका, तथा च आदेशस्य प्रत्ययावयवस्य च सकारस्य इति लभ्यते प्रत्ययशब्दस्य लक्षणां विना उक्तम् इति उक्तम्। सह विवक्षाभावेऽपि सौत्रो द्वन्द्वः इति च स्वीकृतम् इति। एतावान् विचारः अस्माभिः गते पाठे विचारितः। एवञ्च अयं सम्पन्नः 24 पाठः गतपाठः। अधुना तावत् प्रकरणस्यास्य 25 पाठः अत्र भवति आरब्धः। तत्र 25 पाठे अस्मिन् अग्रे तदेव आदेशप्रत्ययोः इत्यत्र यः विचारः उद्ग्रन्थमादाय क्रियमाणः वर्तते तम् ईषद् अग्रे पश्यामः, शृणुमः। कथयति अग्रे, यदि तु आदेशविषये अपि अवयवषष्ठी स्यात्, एवं खलु, तर्हि कः अर्थः स्यात्? आदेशावयवभूतः यः सकारः, यथा प्रत्ययावयवभूतः यः सकारः तस्य इणग् अवर्गाभ्यां परतः विद्यमानस्य षत्वं भवति इति यथा तत्र अर्थः क्रियते, तर्हि आदेशविषये अपि अभेदार्थम् इति अस्वीकृत्य षष्ठेः अवयवार्थमेव यदि स्वीकुर्मः, यदि तु आदेशविषयेपि अवयवषष्ठी स्यात्, नाम प्रकृते अवयवषष्ठी इत्येव यदि कथयामः, आदेशावयवस्य सस्य षः इति तदेव कथेन, नाम अयमर्थः लप्स्यते। तर्हि कः? आदेशावयवस्य सस्य षः इति। तर्हि कथयति, तर्हि तिस्रः तिसॄणाम् इत्यादौ दोषः इति। एवं खलु, तर्हि नाम तिस्रः त्रिचतुरोः स्त्रियां तिसृ इति आदेशः खलु भवति। नाम स्त्रीलिङ्गे त्रिशब्दस्य स्थाने तिसृ इति आदेशः भवति, त्रि इति मूलशब्दस्य स्थाने। अपि च चतुर् इति शब्दस्य स्थाने चतस्र इति आदेशः भवति। अतः तिस्रः चतस्रः इत्यादयः प्रयोगाः, तिस्रः तिसॄणाम् इत्यादयः प्रयोगाः श्रूयन्ते। चतुर्शब्दस्य स्थाने चतस्रणाम् इत्यपि प्रयोगः खलु वर्तते। तर्हि तत्र कथयति, तर्हि तिस्रः तिसॄणां चतस्रः, चतस्रः इत्यत्र क्लेशः नास्ति, क्लेशः अत्रैव वर्तते। तिस्रः तिसॄणाम् इत्यत्र दोषः, इत्यादौ दोषः। दोषः कथं तदवगन्तव्यम्। त्रिशब्दस्य स्थाने कः आदेशः? तिसृ, एवं खलु। तस्य प्रथमाविभक्तेः बहुवचने किं रूपं? तिस्रः। षष्ठीविभक्तेः बहुवचने किं रूपं? तिसॄणाम्। सम्यक्।
इदानीं ततः अर्थः कः कृतः वर्तते? षष्ठ्याः आदेशपक्षेऽपि कः अर्थः कृतः? नाम अवयवार्थः एव स्वीक्रियताम् इति पूर्वपक्षः कश्चन उत्थापितः वर्तते। नाम इहापि अवयवार्थः एव स्वीक्रियताम्, परन्तु तर्हि तदेव इदानीं त्रिशब्दस्य स्थाने तिसृ आदेशः कृतः। इदानीं तस्य आदेशस्य अवयवभूतः यः सकारः, तस्य सकारस्यापि षत्वम् एवं षत्वम् आदेशप्रत्यययोः इत्यनेन षत्वं स्यात्। कुतः? आदेशावयवभूतः अस्ति सः। तिसृ इति तु आदेशो वर्तते। अपि च इणः अपि परतः अयं सकारः अस्ति। कथं? प्रथमः वर्णः कः अस्ति आदेशे? तकारः। द्वितीयः कः? इकारः। तदनन्तरं खलु सकारः। अयं च यः इकारः सः तु इणप्रत्याहारे अन्तर्भवत्येव खलु। तस्य इणप्रत्याहारे अन्तर्भावः अस्त्येव खलु, वा न वा? इणप्रत्याहारे अन्तर्भावः अस्तीति कृत्वा आदेशावयवश्च यः अयं सकारः इति कृत्वा अत्र अस्य सकारस्य षत्वं स्यात्। तर्हि तिस्रः तिसृणाम् इति अनिष्टानि रूपाणि लभ्येरन्, एवं खलु। अतः तदेव उक्तं पूर्वं, नाम आदेशविषयेऽपि यदि अवयवषष्ठी स्यात् तर्हि अयं दोषः स्यात् इति अग्रे कथयति। न च त्रिचतुरोः स्त्रियाम् इत्यत्र आदेशे सकारोच्चारणसामर्थ्यान्न तत्र षत्वमिति वाच्यं। भोः, तत्र आदौ सकारः पठनीयः, तदनन्तरं षत्वं विधानं कर्तव्यम्। एतादृशं गुरुभूतकार्यं कुतः? तदपेक्षया साक्षात् षकारमेव तत्र आचार्यः पठेत्, एवं खलु। यदि तिसृणाम् इति षकारयुक्तानि रूपाणि एव अपेक्षितानि तर्हि तत्र षकारमेव पठेत्। त्रिचतुरोः तिसृ चतसृ इति पठेत्, परन्तु सकारं पठितवान् तर्हि सकारपाठसामर्थ्यादेव अत्र षत्वं न भवति इति यदि भवता उच्यते, आरम्भसामर्थ्यात् तदपि न वक्तव्यं। कुतः? कथयति। तिस्र इत्यत्र नरपरसृपुसृजि स्पृशि स्पृहि स्पृहि सवनादीनाम् इति षत्वनिषेधे चरितार्थत्वात्। रेफे परतः रेफे परतः सकारस्य षकारो न भवति इत्युच्यते। केन? नरपर इत्यादिना सूत्रेण। तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। तत्र नाम तस्मिन् सूत्रे यद्यपि बहूनि निमित्तानि सन्ति, परन्तु अस्माभिः सद्यः यत्र अवधानं कर्तव्यं तद् रपर न रपर इति। रेफपरस्य सकारस्य नाम तादृशः सकारः यस्मात् परतः रेफो भवति। अपि च सृजि स्पृशि स्पृहि सवनादीनाञ्च मूर्धन्यः न भवति, नाम षकारादेशः न भवति इति तस्य अर्थः। तर्हि प्रकृते तिसृ इति आदेशः यः वर्तते, नाम तत्र तिस्रः इत्यत्र पश्यन्तु। तिस्रः इत्यत्र रेफः परतः वर्तते इति कृत्वा प्रकृते षत्वं न भविष्यति, नरपर इति। एवं खलु। तदेव कथयन्नस्ति। तर्हि नाम सकारोच्चारणसामर्थ्यादेव षत्वं न भवति, अतः षत्वं न प्राप्तं भवति इति न वक्तव्यम्। यतः तत्र तिस्रः इत्यत्र नाम तिस्रः इत्यस्मिन् प्रयोगे नरपर इत्यादिना सूत्रेण कथयति इत्यादीनाम् इति निषेधे चरितार्थत्वं, षत्वनिषेधेन चरितार्थत्वात्। निषेधः तत्र तिस्रः इत्यादौ भविष्यति इति प्रयोगे भविष्यति, अतः अस्य सकारपाठस्य तत्र चरितार्थत्वम् अस्ति एव।
एवं खलु? आं, परन्तु तिसॄणाम् इत्यत्र तु चिन्तनीयं। तत्र तु ऋवर्णः अग्रे वर्तते, सः च स्वरः, सः न रेफः। यद्यपि ऋवर्णे रेफांशः भवति, परन्तु स्वरांशोऽपि भवति, रेवांश एव भवति इति नास्ति। परन्तु चारितार्थ्यं भवति, सकारपाठस्य चारितार्थ्यं तिस्रः इत्यादिषु भवति। तथापि दोषस्तु स्थित एव इति तु वक्तुं शक्यते। यदा तिसॄणाम् इत्यादिषु तु निवृत्तिः न जायमाना अस्ति षत्वस्य। एवं खलु? अग्रे कथयति, विसं विसम् इत्यादौ कश्चन प्रयोगः, विसं विसं सकारस्य आदेशावयवतया षत्वापत्तेश्च। एवं खलु? नाम यः सकारः वर्तते विसं विसम्, अत्र सकारः आदेशावयवभूतः वर्तते। अतः कथयति आदेशावयवतया षत्वापत्तेश्च, नाम अत्रापि षत्वं स्यात्। एवं खलु? कथयति नित्यवीप्सयोः इति आष्टमिकद्विर्वचनस्य आदेशरूपतया वक्ष्यमाणत्वात् इति। नाम विसम् इति शब्दस्य द्वित्वं कुर्मः। द्वित्वम् अपि एकप्रकारेण तत्र आदेशभूतः एव खलु वर्तते, मानव। यद्यपि तत्र विसम् इति तद् मृणालम् इति अर्थे उपयुज्यते, तद् अव्युत्पन्नं प्रातिपदिकम् इत्यपि यदि गृह्णीयामः तर्हि अपि तस्य विसम् इत्यस्य यदा द्वित्वं क्रियते तर्हि द्वित्वमपि आदेशभूतमेव भवति खलु। तर्हि द्वित्वविधानानन्तरम् आदेशत्वेन नाम द्वित्वादेशत्वेन अस्य रूपद्वयं श्रूयते विसम् इति शब्दस्य। तर्हि आदेशानन्तरम् अस्य सकारः अस्मिन् अस्ति एव खलु, सः आदेशावयवभूतः सम्पत्स्यते। आदेशावयवभूतः यदि सः सम्पन्नः तर्हि तस्य सकारस्य षत्वमपि स्यात्। तदेव कथनस्ति, विसं विसम् इत्यादौ सकारस्य आदेशावयवतया षत्वापत्तेश्च, नाम अत्र षत्वस्य प्राप्तिः आपत्तिः स्यात् इति। कुतः? नित्यवीप्सयोः इति आष्टमिकद्विर्वचनस्य, नाम अष्टमे भवम् आष्टमिकं, नाम अष्टमाध्याये नित्यवीप्सयोः इत्यादिना इत्यादिभिः सूत्रैः अथवा तेन सूत्रेण यद्वित्वम् उच्यते तेन खलु द्वित्वादेशः विहितः वर्तते विसशब्दस्य विसं विसम् इत्यत्र। तर्हि नाम तादृशद्विर्वचनकार्यस्यापि आदेशरूपता भवति, सोऽपि एकः आदेशः वर्तते। रूपतायाः वक्ष्यमाणत्वात्, नाम अग्रे वक्ष्यते, द्वित्वमपि एकः आदेशः एव। अतः किं प्रतिपादयितुम् इष्यते तावता एतेन विवेचनेन, नाम आदेशपक्षे अवयवषष्ठी न ग्राह्या, दोषाः सन्ति, अभेदार्थषष्ठी एव ग्राह्या। आदेशः यः सकारः, आदेशभूतः यः सकारः, तस्य षत्वम् इत्येव वक्तव्यम् इत्युच्यते। समीचीनं। ततः अग्रे कथयन्नस्ति, पश्यन्तु, प्रत्ययः यः सकारः तस्य इति व्याख्याने तु जिगीषुरित्यादौ एव स्यात्। इदानीं प्रत्ययपक्षे अपि चिन्तनं कुर्वन्नस्ति। प्रत्ययः यः सकारः अत्र, नाम प्रत्ययपक्षे यदि अवयवषष्ठीं न स्वीकुर्मः, तत्र यदि अभेदार्थिकां षष्ठीमेव स्वीकुर्मः तदापि दोषः एव अस्ति। यथा अवयवभूतः यः सकारः, एवमेव अत्रापि प्रत्ययभूतः यः सकारः इति अर्थं कुर्मः, प्रत्ययावयवभूतः यः सकारः इति अर्थं न कुर्मः। तर्हि कथयति विजिगीषु इत्यादावेव स्यात्। विजिगीषु इति नास्ति, जिगीषुः इत्यादावेव स्यात्। एवं खलु? तत्र यथा
चिकीर्षुः, पिपठिषुः, लिलेखिषुः इत्यादयः प्रयोगाः भवन्ति खलु। तद्वद् अत्रापि अयं कश्चन प्रयोगः वर्तते। विजिगीषुः इति प्रकृते तद् जिजये इति धातोः सन्नन्तात् अपि सनाशंसभिक्ष उः इति उप्रत्ययान्तम् इदं रूपं भवति। अत्र तदेव सन् इति प्रत्ययः भवति, तस्य स अत्र अवशिष्यते। पश्चात् सनाशंसभिक्षु उः इत्यनेन उ इति प्रत्ययः विधीयते। यद्यपि सन् भवति तस्य सकारस्यापि स केवलः एव अत्र अवशिष्यते। नाम प्रत्ययः स्वरूपः एव, नाम सकाररूपः एव अत्र अवशिष्यते। अतः कथयति अत्र एव स्यात् किं षत्वं, यत्र तु प्रत्ययावयवभूतः सकारः दृश्यमानः स्यात् तत्र न स्यात्। क्व रामेषु कथयति रामेषु इत्यादौ न स्यात्। कुतः? अवयवषष्ठी नाश्रिता वर्तते। अतः यदि नाश्रीयेत तदा एवं खलु। अतः रामेषु इत्यादौ तु षत्वं न स्यात्, एवं खलु। यद्यपि विजीगीषु इत्यत्रापि सन् अस्ति, परन्तु तदेव सन्नन्तादपि अत्र सनाशंसभिक्ष उः इत्यनेन सूत्रेण उ इति प्रत्ययो भवति। ततः सनः सकारोत्तरवर्ती अकारः गच्छति स इति केवलः प्रत्ययः केवलः सकाररूपः एव तत्र अवशिष्टः भवति। अतः तादृशस्य तत्र प्रत्ययः यः सकारः अत्र वर्तते तस्यैव षत्वं स्यात्। प्रत्ययावयवः सकारः रामेषु सुप् प्रत्यये विद्यमानः यः वर्तते तत्र तु प्रत्ययः कः? सु इति अस्ति। सुप् इति यद्यपि मूलतः पकारस्य इति संज्ञा भवति, एवं खलु। अतः तत्र षकारः न स्यात्। अतः तदेव कथयति अतः आदेशः प्रत्ययावयवश्च इति, प्रत्ययावयवश्च यः सकारः तस्य इति व्याख्यातम्। अतः एव अतीव विचिन्त्य सर्वाम् अपि विचारं कृत्वा तत्र आदेशभूतः यः प्रत्ययः, आदेशभूतः यः सकारः, प्रत्ययावयवभूतश्च यः सकारः इत्यनयोः द्वयोः षत्वं भवति इति तत्र सूत्रस्य अर्थः कृतः। नाम एकापि षष्ठी अत्र अर्थभेदेन आदेशे प्रत्यये च सम्बध्यते, अथवा आदेशेन प्रत्ययेन च सह सम्बध्यते। तस्मात् अत्र अर्थः आदेशः यः सकारः प्रत्ययावयवश्च यः सकारः इति तत्र अर्थः क्रियते। अग्रे कथयति प्रत्ययावयवलक्षणायां च हरिसर्वेषाम् इति निर्देशो लिङ्गम् इति। नाम प्रत्ययस्य अवयवभूतः यः सकारः तादृशस्य षकारः भवति। इत्येतादृशप्रत्ययावयवलक्षणायां गृहीतायां अत्र लक्षणाशब्देन कः अर्थः स्वीकृतः वर्तते इति तु सकृत्प्रौढमनोरमाग्रन्थः एव द्रष्टव्यः। लक्षणया अयम् अर्थः साध्यमानः अस्ति वा, एवं खलु। परन्तु अवयवषष्ठ्या अयम् अर्थः लभ्यते एव खलु। तर्हि लक्षणायाः किं प्रयोजनम् इति तु एतत् सर्वं प्रौढग्रन्थे एव मृग्यं। सद्यः अस्याः पङ्क्तेः अत्र अयमेव अर्थम् अवगच्छामः। यत् प्रत्ययावयवभूतः यः सकारः, नाम प्रत्ययस्य अवयवः यः सकारः तस्य सकारस्य षत्वं भवति। नाम प्रत्ययावयवभूतस्य सकारस्य षत्वं भवति। तत्र हलिसर्वेषाम् इति निर्देशः लिङ्गं भवति। एवं खलु। तर्हि कथं लिङ्गं भवति? तत्र
सर्वेषां सर्वशब्दात् आम् प्रत्ययः आमि सर्वनाम्नः सुट् इत्यनेन तस्य आमः सुडागमः क्रियते। इदानीं यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति कृत्वा सुट् अस्य आमः एव अवयवभूतः वर्तते। प्रत्ययावयवः एषः वर्तते कः सकारः सुटः सकाशात् लब्धः सकारः। यदागमपरिभाषा अस्ति कदाचित् पूर्वं सामान्येन उक्ता वर्तते, मूले तु नागता अस्ति एतावता, तथापि तस्य भावः उक्तः वर्तते अथवा अर्थोऽपि उक्तः वर्तते। कोऽर्थः नाम यः आगमः यस्य विहितः भवति तस्यैव अवयवत्वेन परिगण्यते, पृथक् न परिगण्यते। अतः तत्र सुटः आगमः आमः भवति, आमि सर्वनाम्नः सुट् इत्यनेन। तर्हि तत्र सूत्रकारेण स्वयमुक्तम् हलि सर्वेषां। तर्हि प्रत्ययावयवस्य सकारस्य तेन तत्र षत्वं कृतं वर्तते, अत एव सर्वेषाम् इति रूपं कृतं। यदि प्रत्ययावयवस्य सकारस्य षत्वं नाभीप्सितं स्यात् तर्हि सर्वेषाम् इति न वदेत्, सर्वेषाम् इत्येव वदेत्। परन्तु तथा तस्य व्यवहारः नास्ति, सः सर्वेषाम् उक्तवान्, अतः सूत्रकारस्य अयं प्रयोगः एव प्रकृते लिङ्गं भवति। यत् आदेशप्रत्यययोः इत्यत्र प्रत्ययावयवस्य सकारस्य षत्वं भवति इति अर्थो ग्राह्यः, न तु केवलस्य प्रत्ययभूतस्य सकारस्य एव इति। इति कश्चन विशेषः अत्र वर्तते। अस्तु, नाम अत्र सूत्रार्थस्य इतोपि स्पष्टीकरणं कुर्वन् उद्ग्रन्थस्य सन्दर्भं च यच्छन् व्याख्याता अत्र विशेषम् उक्तवान्। एतेन व्याजेन केचन वा विषयाः अस्माभिः अवगताः स्युरेव इति अहं भावयामि। अग्रे कथयति, पश्यन्तु किं कथयति। विवृताघोषस्येति एवं खलु, तत्र मूले उक्तं खलु विवृताघोषस्य सस्य तादृश एव शः इति। एवं खलु, तत्र यः रामे सु इत्यवस्थायां सकारः खलु वर्तते, सः सकारः नाम तस्य बाह्यप्रयत्नाः के, तदेव कथयति विवृताघोषस्य सस्य तादृश एव सकारः। यद्यपि विवृतविवार अनयोः किञ्चित् सूक्ष्मः भेदः, विवृत् इति आभ्यन्तरप्रयत्नत्वेन पठ्यते, विवार इति बाह्यप्रयत्नत्वेन श्रूयते। तर्हि अत्र किमुक्तं, विवृत अघोषस्य इत्युक्तं। तर्हि नाम विवृतम् इति आभ्यन्तरप्रयत्नः अस्ति, अघोषः इति बाह्यप्रयत्नः वर्तते। विवृत् इत्यनेन सामान्येन वयं तद् विवार इत्यपि गृहीतुं शक्नुमः। नाम अत्र प्रयत्नपक्षे पश्यामः, बाह्यप्रयत्नपक्षे यदि पश्यामः, उभयथापि साम्यम् अस्ति वा न वा इति एकवारं परिशीलयामः। किं कथयति, मूले आदौ मूलपङ्क्तिं पश्यन्तु, ततः व्याख्यायां प्रवेक्ष्यामः। विवृत अघोषस्य नाम विवृताघोषस्य, विवृतश्चासौ एवं विवृतश्चासौ अघोषश्च, विवृताघोषः कः, सकारः। क्व वर्तते, रामसु इत्यवस्थायां यः सकारः वर्तते सः सकारः, तस्य सकारस्य तादृश एव शः इत्युच्यते, नाम तादृशः एव षकारः भवति इति। एवं खलु, पश्यन्तु तस्य बाह्यप्रयत्नानि यदि पश्यामः वयं सकारस्य, के सन्ति, विवारः, श्वासः, अघोषः, महाप्राणश्च वर्तते।
अतः अस्य स्थाने तादृशः एव विवारः श्वासः अघोषः महाप्राणश्च षकारः भवति। सकारोऽपि महाप्राण एव किल। आभ्यन्तरप्रतनान् पश्यामः यदि शशसाः ऊष्माणः शशसाः ऊष्माणः विवृतम् ऊष्मणां स्वराणां च आभ्यन्तरप्रतनसाम्यमपि वर्तते। अतः मूर्धन्य तत्र आदेशप्रत्ययोः इत्यनेन सूत्रेण सकारस्य षकारादेशः भवति इति नोच्यते, परन्तु किमुक्तं सकारस्य मूर्धन्यादेशः स्यात् इत्युच्यते। तथा अनुवृत्तिवशात् तादृशः अर्थः लभ्यते। यद्यपि षकारः मूर्धन्य एव, एवं खलु। षकारः सत्यं, षकारः मूर्धन्यः एव उच्चारणस्थानसाम्यात्, परन्तु तस्य नैव उच्चारणस्थानसाम्यं नास्ति अत्र। नाम षकारः मूर्धन्यः एव मूर्धस्थानत्वात्, एवं खलु। तर्हि प्रकृते अस्य सकारस्य स्थाने कः मूर्धन्यः आगच्छेत्? मूर्धन्यवर्णाः तु बहवः सन्ति। ऋषाणां मूर्धा इति खलु उच्यते। ऋवर्णः आगच्छेत् वा, टवर्गात् कोऽपि वर्णः आगच्छेत् वा, षकारः आगच्छेत् वा अथवा णकारः आगच्छेत् वा इति चेत् तत्र निर्णयः क्रियते प्रयत्नैः, आभ्यन्तरप्रयत्नैः बाह्यप्रयत्नैश्च, एवं खलु। अतः विवृताघोषस्य सस्य तादृशः एव षकारः भवति। विवृत् अर्थात् तत्र आभ्यन्तरप्रयत्नः वर्तते, अघोष इति बाह्यप्रयत्नः वर्तते। तर्हि तत्र जिज्ञासा जायते। विवृतस्य तु ग्रहणं मूले पङ्क्तौ कृतं, परन्तु केवलस्य अघोषस्य एव ग्रहणं कुतः? सर्वे बाह्यप्रयत्नाः कुतः न उच्यन्ते इति चेत् मुख्यः गृहीतः। आभ्यन्तरप्रयत्नेषु तु विवृतस्य ग्रहणं कृतमेव, बाह्यप्रयत्नेषु मुख्यः एकः अघोषः गृहीतः। अन्येषाम् अस्माभिः बोधः करणीयः अथवा अवगन्तव्यम् अथवा स्मर्तव्याः बाह्यप्रयत्नाः। ते सर्वेपि प्रकृते षकारस्यापि वर्तन्ते बाह्यप्रयत्नाः, ये सकारस्य वर्तन्ते। अतः षकारः सकारस्य स्थाने आगत्य तिष्ठति, आभ्यन्तरप्रयत्नसाम्यमपि भवति इत्येकम्। अन्यानि अपि प्रयोजनानि अत्र वर्तन्ते। केवलस्य विवृतस्य केवलस्य च अघोषस्य एव ग्रहणस्य मूलपङ्क्तौ तत्र काचित् विवक्षा अस्ति ग्रन्थकारस्य, तद् व्याख्याता बोधयिष्यति। तां विवक्षां व्याख्याता बोधयिष्यति। अतः व्याख्यायाम् अधुना प्रविशामः। किं कथयति पश्यन्तु। मूर्धन्यत्वं ऋटुरशेषु अवशिष्टं, ऋटुषेषु एवम् अविशिष्टम्, अवशिष्टमिति न अविशिष्टम् इति। नाम मूर्धन्यादेशः उक्तः, तन्मूर्धन्यं तु ऋवर्णे अपि वर्तते, टवर्गे अपि वर्तते, रेफे अपि वर्तते, षकारे अपि वर्तते, एवं खलु। अतः णकारस्तु टवर्गे अन्तर्भवति। एवं सम्यक्, अस्तु। मया पूर्वं णकारः अपि पृथक् परिगणितः, तत् सम्यक् कुर्वन्तु। तथा नास्ति, णकारोऽपि टवर्गे एव खलु भवति। अस्तु, तर्हि नाम सर्वेषु अपि वर्तते मूर्धन्यत्वं। तर्हि सर्वस्मादपि कः वा आगच्छेत् षकारस्य स्थाने? कथयति अग्रे, विवृतत्वरूपाभ्यन्तरप्रयत्नवतः। नाम आभ्यन्तरप्रयत्नं विवृतं वर्तते, कस्य? सकारस्य, तादृशस्य इत्यर्थः। नाम तादृशप्रयत्नवतः। अग्रे कथयति अघोषरूपबाह्यप्रयत्नवतश्च। नाम अघोषः इति बाह्यप्रयत्नः वर्तते यस्य सकारस्य, तस्य तादृशस्य सकारस्य, तदुभयात्मकः षकारः एव भवति इत्यर्थः। नाम यः षकारः तादृशः एव खलु विवृतप्रयत्नवान्
अघोषबाह्यप्रयत्नवान् च, अतः सः षकारः एव अत्र भवति इति। एवं खलु कथयति टकारनिवारणाय आद्यं विशेषणम्। आद्यं विशेषणं किमस्ति? विवृतम्। एतेन टकारः निवृत्तः भवतु, टकारः अस्य स्थाने नागच्छतु, अतः विवृतम् उक्तम्। टकारस्तु विवृतप्रयत्नवान् नास्ति। कुतः? कादयो मावसानाः स्पर्शाः, सः तु स्पृष्टप्रयत्नवान् वर्तते, अतः आद्यं विशेषणं दत्तं, किं? विवृतम् इति। अग्रे उच्यते ऋकारवारणाय द्वितीयं नाम अघोषः इति। नाम तत्र ऋटुरषेषु ऋवर्णः अपि वर्तते खलु, तस्य निवारणाय तत्र अघोष इति विवरणं तत्र प्रदत्तं मूले। ऋवर्णस्तु अघोषः नास्ति खलु, सः तु घोषः भवति। अतः तस्य नाम ऋटुरषाः ये वर्तन्ते तेषु ऋकारोऽपि निवृत्तः भवति, टवर्गोऽपि निवृत्तः भवति। एवं खलु इति एतदर्थम् एतद्विशेषणद्वयं वर्तते। तथा चेत् रेफः अपि निवर्तनीयः खलु, वा न वा? ऋटुरषाणाम् ऊर्धा इति खलु उच्यते। यरलवाः अन्तस्थाः, एवं खलु उच्यते, सः अन्तस्थवर्णः वर्तते। ईषद्विवृतमन्तस्थानाम् इति खलु। शशसाः ऊष्माणः, विवृतम् ऊष्माणां स्वराणां च इति खलु उच्यते। सत्यं, रेफः अपि प्रयत्नभेदादेव निवृत्तः भवति, परन्तु अनयोः द्वयोः एव निवारणाय तत्र विशेषणद्वयं प्रदत्तं विवृताघोषस्य इत्यत्र किं स्वारस्यं? तर्हि रेफवनिवारणाय अपि किमपि विशेषणं तत्र देयं खलु इति चेत् ग्रन्थकारः स्वतन्त्रः इह इत्येव वक्तव्यम्। अथवा सामान्येन तु अवगतमेव, नाम मूलपङ्क्तिः किं नाम विवृत् इत्यनेन आभ्यन्तरवर्तनः ग्राह्यः, अघोष इत्यनेन अघोष इति प्रयत्नसाम्यं ग्राह्यम्। अपि एकस्य एव बाह्यप्रयत्नस्य साम्यं नास्ति तत्र, सर्वेपि चत्वारः एव बाह्यप्रयत्नाः भवन्ति, तेषां सर्वेषामपि अत्र साम्यं वर्तते। परन्तु जिज्ञासा का नाम यथा व्याख्याता कथयन् अस्ति टकारनिवारणाय, पुनः अथवा टवर्ग इति वदेत्, टवर्गनिवारणाय केवलस्य टकारस्य एव ग्रहणं कुतः कृतवान्? टवर्गनिवारणाय आद्यं विशेषणं विवृतम् इति, ऋकाररेफनिवारणाय इति वा वक्तव्यं द्वितीयं विशेषणम् अघोषस्य इति। ततः सर्वेषामपि निवृत्तिः भवति इति वा व्याख्यात्रा व्याख्यानं कर्तव्यम्। अस्तु, तथापि विषयस्तु स्पष्टः एव वर्तते। यतः राम, रामे, सु इत्यत्र इणः एकारात् परतः सुप् इत्यस्य प्रत्ययस्य अवयवभूतः यः सकारः, तस्य स्थाने मूर्धन्यवर्णेषु षकारः एव आगन्तुं शक्नोति। षकारातिरिक्तम् अथवा षकारभिन्नाः ये मूर्धन्यवर्णाः सन्ति तैः वर्णैः सह प्रयत्नसाम्यं न भवति इति कृत्वा अन्ये निवृत्ताः भवन्ति, तावदेव। एवं खलु। आम्, कथयति अग्रे रामेष्विति, नाम ततः षत्वं भवति, रामेषु इति रूपं सिद्धं भवति इत्यर्थः। सम्यक् इति सूत्रस्य उदाहरणं तु सम्पन्नं, परन्तु अधुना प्रकृते कानिचन प्रत्युदाहरणानि वर्तन्ते, तानि अस्माभिः वर्तन्ते द्रष्टव्यानि।
तानि अपि वक्ष्यन्ते। ततः पूर्वं व्याख्याता किमपि कथयन्नस्ति। पश्यन्तु, ननु सु इत्यस्य व्यपदेशिवद्भावेन, व्यपदेशिवद्भावो नाम कस्मिंश्चित् एकस्मिन्नेव आद्यन्तवद्भावस्य आरोपः। सः एव आद्यः, सः एव मध्यमः, सः एव अन्त्यः, अन्तिमः इत्येवं रीत्या उच्यते। व्यपदेशिवद्भावेन सुबन्तत्वेन, नाम राम रामे सु इत्यवस्थायां सु इति अस्ति खलु, तत्र उच्यते व्यपदेशिवद्भावेन सुबन्तत्वेन पदत्वात्। नाम सु एषः कस्य पदत्वात्? सु इत्यस्य। सु इत्यस्य एवं रीत्या पङ्क्तिः आरब्धा अस्ति, अतः तत्र अवधानं कुर्मः। सु इत्यस्य व्यपदेशिवद्भावेन सुबन्तत्वेन पदत्वात्, नाम एषः सु स्वस्यैव अन्ते भवति। कुतः? व्यपदेशिवद्भावेन। एषः एव आदिः, एषः एव अन्त्यः, अयं व्यपदेशिवद्भावः। तर्हि स्वस्य एव अन्ते भवति। कथयति? व्यपदेशिवद्भावेन सुबन्तत्वेन पदत्वात्। नाम तर्हि अस्य सुबन्तत्वं सम्पद्यते, सुबन्तत्वात् अस्य पदत्वमपि अस्ति एव। अग्रे कथयति सात्पदाद्योः इति षत्वनिषेधः स्यात्। एवं खलु? पदादेः सकारस्य षत्वं न भवति इति उच्यते। केन? सात्पदाद्योः इत्यनेन सूत्रेण। पूर्वमपि इदं सूत्रं चर्चितं कस्मिंश्चित् प्रसङ्गे। पुनः विस्मृतं चेत् सकृतस्य गत्वा अर्थः द्रष्टुं शक्यते। सरलः अर्थः मया उच्यमानः एव अस्ति, यत् पदस्य आदौ यदि सकारः तस्य प्राप्तं षत्वं न भवति, आदेशप्रत्ययोः इत्यनेन प्राप्तं षत्वं न भवति, निषिध्यते। तर्हि सु इति व्यपदेशिवद्भावेन स्वस्यैव अन्ते प्राप्तः, स्वस्यैव अन्त्यः सञ्जातः। तर्हि स्वस्यैव अन्ते अयं सु इति जातः। सु नाम एषः सु, सुप् अस्ति इत्यर्थः, रामेषु इत्यत्र। स्वस्यैव अन्ते यदि सम्पन्नः, तर्हि सु इति प्रत्ययस्य इदानीं पदत्वं सम्पन्नम्। एवं खलु? नाम यद्यपि अत्र तु सा अनिष्टता एव, नाम एषा व्यपदेशिवद्भावः, व्यपदेशिवद्भावाख्या व्यवस्था अत्र तु अनिष्टतामेव जनयेत्, परन्तु अन्यत्र अस्याः प्रयोजनं भवति। यथा राम इत्यादिषु अन्ते विद्यमानस्य अकारस्य टिसंज्ञा आश्रीयते। कथं? व्यपदेशिवद्भावेन एव खलु, आद्यन्तवदे कस्मिन्, एवं खलु? तर्हि अत्र कथयन्नस्ति, नाम सुबन्तत्वेन पदत्वात् सात्पदाद्योः इति षत्वनिषेधः स्यात्। नाम व्यपदेशिवद्भावेन एषः सु स्वस्यैव आदिः सम्पन्नः, स्वस्यैव च अन्त्यः सम्पन्नः। अतः अन्त्ये अस्य सुप् अस्ति। इदानीं सुप् अस्ति कृत्वा, सुप् अस्ति इति कृत्वा इदानीम् एषः सु अपि पदत्वं भजते। सुप्तिङन्तं पदम् इत्यनेन पदत्वं भजते चेत् अस्य पदस्य आदौ आगतः सकारः, नाम अपरः सु तत्र न दृश्यते, परन्तु तदेव व्यपदेशिवद्भावेन एतादृशः अतिदेशः क्रियते, अतः एवं रीत्या तत्र दर्शनं भवति। एवं खलु? अतः षत्वनिषेधः स्यात्। षत्वनिषेधः यदि स्यात् तर्हि रामेषु इत्येव रूपं स्यात्, अपेक्षितं तु रामेषु। कथयति इति चेन्न, नाम यदि एवम् उच्यमानमस्ति भवता तर्हि तथा न शङ्कनीयम्। कुतः? समाधानमस्ति। कथयति प्रत्ययग्रहणे यस्मात् सः विहितः तदादेरेव ग्रहणात्। प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणम् इति खलु उच्यते। तर्हि प्रकृते प्रत्ययः वर्तते, सः सु, कः प्रत्ययः? सुप्रत्ययः। सः कस्मात् विहितः? राम इति शब्दात् विहितः, तदादेः एव ग्रहणं भवति। सु इत्यस्मात् आदौ यः वर्तते राम, तावत्पर्यन्तस्य एव समुदायस्य अत्र ग्रहणं भवति। अतः तदादेः एव ग्रहणात् प्रकृतिव्यपदेशिवद्भावो न प्रवर्तते। सु इति व्यपदेशिवद्भावेन स्वस्य
अन्त्यस्य एव स्वस्य अन्त्यस्यापि ग्रहणं कर्तुं न शक्नोति। यदि व्यवदेशीवद्भावेन तत्र सः स्वस्य एव आदिः जायमानः वर्तते, स्वयमेव सः स्वस्य अन्ते च जायमानः वर्तते, तर्हि तदन्तस्य ग्रहणं न भविष्यति। केवलस्य तदादेः एव ग्रहणं भवति। प्रकृते च सुप्रत्ययः कस्मात् विहितः? राम इति शब्दात् विहितः वर्तते। अतः तदादेः एव ग्रहणं भवति। तदन्तस्य व्यवदेशीवद्भावेन सुप्रत्ययस्य सुप्रत्ययान्तस्य तु ग्रहणमत्र न भवति। कुतः? सुप्रत्ययः प्रकृते रामशब्दात् विहितः वर्तते। रामशब्दं विना सुप्रत्ययः उपस्थितः भवितुं नार्हति। काचित् प्रकृतिः अपेक्षिता। व्यपदेशीवद्भावः तं सुप्रत्ययं तस्य अन्ते कर्तुं शक्नोति। तं सुप्रत्ययमेव तस्य अन्तिमं कर्तुं शक्नोति, परन्तु रामशब्दः यावता नास्ति तावता सुप्रत्ययस्य उपस्थितिरेव न भवति। अनुपस्थितश्च यः सुप्रत्ययः तत्र व्यपदेशीवद्भावेन प्रयोजनं नास्ति। कुर्वन्तु तत्र व्यपदेशीवद्भावः कृतश्चेदपि किं, का हानिः? बहु षत्वनिषेधः, का हानिः? प्रकृते तु रामशब्दादेव सुप्रत्ययः विहितः वर्तते। अतः प्रकृते तदादेरेव ग्रहणं भविष्यति। व्यपदेशीवद्भावेन लब्धस्य सुप्रत्ययान्तस्य सोर्ग्रहणं न भविष्यति। तदेव कथयति तदादेः एव ग्रहणादित्यलम्। एतावान् विचारः अत्र पर्याप्तः इति कथयति। ततः तत्र प्रत्युदाहरणविचारः आरभ्यते। तत्र मूले पृच्छते आदौ किम् इणकोः किं रामस्य इति। नाम यदि इणकोः इति अधिकारः न क्रियेत तर्हि इणकवर्गाभ्यां तत्र भिन्नः यः वर्तते वर्णः, तस्मात् परतः विद्यमानस्य तत्र प्रत्ययावयवस्य सकारस्य षकारः स्यात्। तर्हि किं तत् स्थलं तद् प्रदर्शयति, किं रामस्य इति। रामस्य इत्यत्र भवन्तः पश्यन्तु, रामशब्दात् ङस् प्रत्ययः, ङसः स्थाने स्यादेशः क्रियते। अयं यः आदेशः तस्मिन्नपि सुप्तोधर्मः वर्तते एव स्थानिवद्भावेन। अयञ्च प्रत्ययावयवः सकारः, नाम सुप्तोधर्मः स्यादेशे अस्ति इति कृत्वा सः प्रत्ययोऽपि वर्तते एव खलु। अतः प्रत्ययावयवः यः सकारः, सः सकारः अकारात् परतः वर्तते, इणकवर्गाभ्यां परतः नास्ति। यदि तु इणकोः इति नोच्येत इति अधिकारः अत्र नारभ्येत तर्हि प्रकृते इणः परतः कवर्गाच्च परतः नास्ति सकारः यदि अपि, तर्हि अपि तस्य षत्वं स्यात्, रामस्य इति अनिष्टं रूपं स्यात्। अतः रामस्य इत्यादिषु षत्वं यथा न भवेत् तदर्थं तत्र इणकोः इत्युच्यते। समीचीनम् इति प्रथमं प्रत्युदाहरणम्। अग्रे कथयति पश्यन्तु। व्याख्यातः सुपिसाविति। तत्र मूले पृच्छति आदेशप्रत्यययोः किम् इति। नाम आदेशप्रत्यययोः इति किम् उच्यते, कुतः उच्यते? आदेशभूतः यः सकारः, प्रत्ययावयवश्च यः सकारः, तस्य षत्वं भवति इति कुतः उच्यते?
तर्हि तत्र उच्यते, यदि तथा न उच्यते तर्हि सुपीः सुपिसौ सुपिसः इत्यादिषु अपि षत्वं स्यात्, अनिष्टानि रूपाणि स्युः। तत्र कथयति किं नाम सर्वत्रापि अथवा क्व इति कथयन् अस्ति, पश्यन्तु। पिस् गतौ क्विप्, एवं खलु। नाम पिस् गतौ इति धातुः वर्तते, तस्मात् क्विप् इति प्रत्ययः क्रियते। सम्यक्। तर्हि कथयति धातुसकारोऽयं, नाम सु इति आरम्भे तस्य वद् शोभनार्थे, शोभनश्चासौ पीश्च सुपीः एवं खलु। पीः कः? गतेः कर्ता, पिस् गतौ इति अस्ति खलु, तत्र कर्तृर्थे अपि क्विप् यदि विहितः तर्हि पीः इति भवति, एवं खलु। शोभनश्चासौ पीश्च सुपीः, सुपिस् इति मूलशब्दः अत्र भवति सकारान्तः। तत्र कथयति धातुसकारोऽयं, व्याख्याता स्पष्टं कुर्वन्नस्ति प्रत्युदाहरणस्वारस्यं। धातुसकारोऽयं नत्वादेशः न तु आदेशः, नाम आदेशः नास्ति एषः, धातोः एव सकारः। कथयति नापि प्रत्ययावयवः, प्रत्ययस्य अवयवोऽपि नास्ति अयम्। इणः परतः तु वर्तते वा न वा? सुपिस् पकारात् परतः इण वर्तते, ततः परतः अयं सकारः वर्तते। अतः सुपिसौ इत्यत्र बहुवचने च श्रूयते, सुपिसः प्रथमपुरुषे तु नापि श्रूयते, क्षन्तव्यम्, एकवचने तु नापि श्रूयते, तत्र तु विसर्गः अस्ति। परन्तु सुपिसौ इत्यत्र धातोः सकारः दृश्यते, सुपिसः इत्यत्रापि धातोः सकारः श्रूयते, दृश्यते च। यदि आदेशप्रत्यययोः इति नोच्येत तर्हि आदेशभूतः यः सकारः नास्ति, यथा पिस् इत्यत्र प्रत्ययावयवभूतश्च यः सकारः नास्ति, तादृशस्य सकारस्यापि षत्वं स्यात्। तर्हि सुपीः सुपिषौ सुपिषः इत्यादीनि अनिष्टानि रूपाणि स्युः। तानि मानि अनिष्टानि रूपाणि यथा न स्युः तदर्थम् आदेशप्रत्यययोः इति सूत्रं क्रियते। समीचीनं। ततः पुनः प्रत्युदाहरणान्तरम् उपस्थापयति, पृच्छति, मूले पश्यन्तु। अपदान्तस्य किम्? अपदान्तस्य इति कुतः उच्यते? अपदान्तस्य मूर्धन्यः इति अधिकारः खलु कृतः, तस्मात् अपदान्तस्य इत्यर्थः खलु लभ्यते। तत् कुतः उच्यते? नाम अयं सकारः पदस्य अन्ते न भवेत्, अपदान्तः एव स्यात्। तत् कुतः उच्यते इति चेत् हरिस्तत्र इत्यादिषु पदान्ते विद्यमानस्य सकारस्यापि षत्वं यथा न स्यात्, एवं खलु। हरिसु तत्र, हरिस् तत्र, हरिरु तत्र, हरिर तत्र, हरिः तत्र, हरिस्तत्र, अवस्थाः उक्ताः। कथं कथम् इमाः अवस्थाः लभ्यन्ते तत् सर्वं सन्धिप्रकरणे अस्माभिः पठितं वर्तते, भवन्तः जानन्ति। तर्हि हरिस् तत्र इत्यत्र यः विसर्गस्य सकारः जातः, सः सकारः पदस्य अन्ते वर्तते। सोः सकाशात् सः सकारः लब्धः वर्तते, तच्च पदस्य अन्ते वर्तते, सुप्तिङन्तं पदमित्युच्यते इति कृत्वा। इणः परतः वर्तते, रेफात् परतः इकारः, सः इण् प्रत्याहारस्थः, तस्मात् परतः सकारः वर्तते, पदस्य अन्ते अस्ति, सत्यं। सन्धिवशात् सकारत्वेन श्रूयमाणः वर्तते, सत्यं, सन्धिकार्यवशात्, एवं खलु। तथापि यदि अपदान्तस्य इति नोच्येत तर्हि प्रकृते अस्य सकारस्यापि षत्वं स्यात्। हरिष् तत्र, तदनन्तरं ष्टुत्वं स्यात्, हरिष्
हरिष्टत्र हरिष्टत्र इति अनिष्टः प्रयोगः स्यात्। अतः अत्र षत्वं न स्यात् इति कृत्वा विचिन्त्य सूत्रकारेण तत्र अपदान्तस्य मूर्धन्यः इत्यत्र अपदान्तस्य इति ग्रहणं कृतं वर्तते इत्यर्थः। समीचीनम्। अग्रे किं कथयति मूले? एवं कृष्णमुकुन्दादयः इति। इति अकारान्तपुल्लिङ्गशब्देषु रामशब्दविषये विशेषः सम्पन्नः। यद्यपि सर्वस्यापि अकारान्तपुल्लिङ्गशब्दस्य विशेषाः इतोपि अवशिष्यन्ते। यतः सर्वनामशब्दाः चर्चनीयाः वर्तन्ते। ते तु सर्वनामशब्दाः इतोपि आरब्धव्याः सन्ति, अचिरेण आरप्स्यन्ते, इतोपि न पठिताः वर्तन्ते। एवं किल? तर्हि सर्वनामशब्दभिन्नशब्दाः ये कृष्णमुकुन्द इत्यादयः वर्तन्ते, कृष्ण, मुकुन्द, वृक्ष, पाद, हस्त, गुल्फ, एतादृशाः तत्र एतादृशः अनेकः शब्दः यः अकारान्तः वर्तते सः एवमेव रामशब्दवत् सेत्स्यति। सर्वनामशब्दान् विहाय सर्वनामशब्देषु काश्चन व्यवस्थाः विशिष्टाः वर्तन्ते इति रामशब्दगतः विशेषः अत्र भवति सम्पन्नः। परन्तु उत्तरत्र प्रकरणस्य अग्रिमभागे अथवा अग्रिमेषु प्रकरणेषु एतावता याः व्यवस्थाः पठिताः तासाम् अग्रिमे प्रकरणे मुहुर्मुहुः आवश्यकता अस्माकं पुरतः भविष्यति। समीचीनं भवतु। इदानीं वयं सर्वनामप्रकरणे प्रविशामः। अजन्तपुल्लिङ्गप्रकरणे तत्रापि विशिष्य अकारान्तसर्वनाम प्रकरणे अकारान्तपुल्लिङ्गसर्वनामप्रकरणे प्रविशामः। महान्तः विचाराः अत्रापि कर्तव्याः वर्तन्ते। तत्तत् लिङ्गसम्बद्धप्रकरणे षड्लिङ्गप्रकरणेष्वपि षट्सु लघु एषु प्रकरणेष्वपि लघुषु एषु प्रकरणेष्वपि तत्र सर्वनामशब्दानादाय महान् कश्चन विचारः करिष्यते। किञ्च एते सर्वनामशब्दाः अतीव प्राधान्यं मुख्यताञ्च भजते संस्कृतभाषायाः प्रयोगे। प्रायशः अस्माकं तादृशं वाक्यं मुखात् विरलमेव निर्गच्छति यस्मिन् वाक्ये भवन्तः मामेव शृण्वन्तः स्युः अथवा मया यद् उच्यमानं वर्तते तत्र किमपि वाक्यम् अथवा वयं यत् किमपि वदामः तत्र तादृशं वाक्यं विरलमेव भवति यत्र सर्वनामशब्दस्य श्रवणं न स्यात्। यः कोऽपि कश्चन एको वा अवरतः नाम न्यूनातिन्यूनम् एको वा शब्दः तत्र सर्वनामशब्दः वाक्ये भवत्येव। अतः जागरूकतया सर्वनामशब्दानां विषये अस्माभिः अग्रे ज्ञातव्यं वर्तते। अपि च प्रतिलिङ्गम् अतः तत्सम्बद्धं सूत्रं पठिष्यते। तत्र व्याख्याता कथयन् अस्ति, अथ सर्वादिशब्देषु सर्वनामकार्यं विधास्यन् सर्वनामसंज्ञामाह। नाम सर्वादयः शब्दाः वर्तन्ते, अग्रे पठिष्यन्ते। ते 35 संख्याकाः भवन्ति। तेषु सर्वनामकार्यं कर्तव्यं वर्तते। परन्तु सर्वनामकार्यं कदा अस्माभिः कर्तुं शक्यते? यदा प्रथमतया इदं ज्ञास्यते यत् सर्वनाम नाम किम् किं नाम सर्वनाम इति। अतः तदर्थं तद्वयम् अग्रिमे पाठे पठिष्यामः। तस्य सूत्रस्य आरम्भम्
अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य तृप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकरणस्यास्य अजन्तपुल्लिङ्गप्रकरणस्यास्य पञ्चविंशः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।